हरे ओम स्वस्तिन इंद्रो बृहस्पतिः स्वस्तिनः पूषा विश्ववेदाः स्वस्तिनस्तार्क्ष्यो अरिष्टनेमिः स्वस्तिनः बृहस्पतिर्दधातु प्रेषादस्मा मारुतः वृष्णिमात्तरः शुभं जावानाब्धिरथे भुजन्मयः निर्जीवान् मानवः सूरचक्षुषो विश्वेन्नोद्देव अवसागवन्निह भद्रं कर्णेभिः शृणुयामदेव भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुव पुंससनाभिर्व्यसे महि देवहितं जदायुः शतमिन्नु शरदो अन्ते देवाजग्रान्नक्षत्र जरसन्तानो नाम्मा पुत्रासो जत्र पितर भवन्तु मानं मध्यारीरिकतार्युगन्तोः आदित्यद्योरादितिरन्तरिक्षमदितिर्माता स पिता स पुत्रः विश्वेदेवा आदितिः पञ्चजना आदितिजातमदितिजनित्वं द्योः शान्तिरन्तरिक्षगुं शान्तिः पृथ्वी शान्तिरापः शान्तिरक्षरयः शान्तिः वनस्पतयः शान्तिर्विश्वेदेवाः शान्ति ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः श्यामा शान्तिरेधि ओम शान्तिः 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 सुशान्ति भवतु सर्वारिष्ट शान्ति भवतु ओम श्रीमहागणाधिपतये नमः ओम लक्ष्मीनारायणाभ्यां नमः ओम उमामहेश्वराभ्यां नमः ओम बाणहिरण्यगर्भाभ्यां नमः ओम सदेवृंदराभ्यां नमः ओम माता पितृचरण कमलेभ्यो नमः ओम इष्टदेवताभ्यो नमः ओम कुलदेवताभ्यो नमः ओम ग्राम देवताभ्यो नमः ओम स्थान देवताभ्यो नमः ओम वास्तुदेवताभ्यो नमः ओम सर्वेभ्यो देवेभ्यो नमः ओम सर्वेभ्यो ब्राह्मणेभ्यो नमः ओम सिद्धि बुद्धि सहिताय स्मर महागणाधिपतये नमः।